जपाकुसुमसङ्काशम् काश्यपेयं महाद्वितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। त्र्यङ्गुकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुकाञ्चनसंनिभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दगृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनेश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहु प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतु प्रणमाम्यहम्। इति व्यासमुखोद्गीतं य पठेत् सुसमाहितं दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यं तूलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ता सर्वाः प्रशवं यान्ति व्यासो ब्रूतेन संशयः। इति श्री व्यासविरचित आदित्यादि नवग्रहस्तोत्रं सम्पूर्णम्।